अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचंद्र परब्रह्मणे नमो नमः। इदानीं विश्वेश्वरं शाम्बमूर्तिं प्रणिपत्य गिरान् गुरुम् एकांशेतान् गुर्वे तर्कसङ्ग्रहदीपिकाम्। तर्कसङ्ग्रहदीपिकायां पठितं विषयमस्ति रामायणं। मया क्वचित् केनचित् महात्मा स्वामी वेदार्थानन्दस्वामिना लिखितं कुत्रचित् दृष्टमासीत्। तत्तु सम्यक् अस्ति, केवलं ज्ञानार्थमेव। तैः किमुक्तमिति इदानीं सर्वेषाम् अग्रे किञ्चित् प्रस्तुतीकर्तुम् इच्छामि। मानादीना मेयसिद्धिः इति शास्त्रप्रसिद्धः न्यायः। प्रमाणैरेव सर्वेषां प्रमेयाणां ज्ञानं जायते। प्रमेयम् अधिजातं यद् ज्ञानं भवति तद् तात्विकं वा न वा इति कथं निर्णयः इत्युक्ते तात्विकस्यैव ज्ञानस्य श्रेयस्करं खलु। तत्त्वज्ञानात् निःश्रेयसः अधिगमः इति उक्तं। तत्त्वज्ञानादेव मोक्षसिद्धिः इत्युक्तम्। अतः तात्विकज्ञानमेव यथार्थज्ञानम् अथवा प्रमा इत्युच्यते। एवञ्च प्रमायः प्रमात्मनिश्चयः कथं क्रियते इति शास्त्रकाराणां मुख्यविषयः अस्ति। उत्पन्नायाः प्रमायाः प्रमात्मनिश्चये जाते तदा येन कारणेन सा प्रमा समुत्पन्ना तत् कारणं प्रमाणम् इत्यपि निश्चयते। प्रमाणाद् उत्पन्नं हि ज्ञानं प्रमाश्रयः। एवञ्च प्रमाणाद् उत्पन्नम् अथवा प्रामाणिकत्वं यत्र वर्तते तत्रैव प्रमात्वमपि वर्तते इति ज्ञाने क्रियमाणः प्रमात्वविचारः प्रामाण्यविचारः भवति। अत एव ज्ञानस्य प्रमात्वविषये दार्शनिकानां यः वादः वर्तते सः प्रामाण्यवादः इत्यपि प्रसिद्धः अस्ति। प्रामाण्यं नाम ज्ञानस्य अर्थपरिच्छेदसामर्थ्यम् इति। एवञ्च तद् असामर्थ्यम् अप्रामाण्यम् इति सिद्ध्यति खलु। प्रामाण्य अप्रामाण्ययोः ज्ञानधर्मके एव उत्पत्तिः भवति, ग्रहणं भवति। ज्ञप्तिः, ग्रहणम् इत्युक्ते ज्ञप्तिः अपि भवति, न्यायः। अनयोश्च ज्ञानगतयोः प्रामाण्य अप्रामाण्ययोः उत्पत्तिः ज्ञप्तिः च तत्तत् शास्त्रानुसारेण स्वतः वा परतः वा गृह्यते। ज्ञानस्य या उत्पादक सामग्री यदि तयैव ज्ञाने प्रामाण्यमपि गृह्यते चेत् तत् उत्पत्तौ स्वतःस्थम् इत्युच्यते। ज्ञानस्य या ग्राहक सामग्री तयैव सामग्र्या यदि ज्ञानगतं प्रामाण्यं गृह्यते चेत् तद् प्रामाण्यस्य ज्ञप्त्वा स्वतःस्थम् इत्यपि उच्यते। एवमेव ज्ञानोत्पादक सामर्थ्य सामग्री वर्तते खलु। ज्ञानोत्पादक सामग्री भिन्न सामग्र्या यदि ज्ञानम् उत्पद्यते चेत् तत्र उत्पत्तौ प्रामाण्यस्य उत्पत्तौ परतस्थम् इति उच्यते। यदि ज्ञानग्राहक सामग्री भिन्न सामग्र्या ज्ञानगत प्रामाण्यं गृह्यते चेत् तत् ज्ञप्तौ प्रामाण्यस्य परतस्थम् इति उच्यते। अप्रामाण्यस्य विषयेपि एवमेव स्वीकर्तव्यं भवति। स्वतः प्रामाण्यलक्षणम् अप्रामाण्यलक्षणं च एवं स्वीक्रियते। तदा विद्यारण्यस्वामिनः किं वदन्ति, प्रामाण्यत्व अप्रामाणत्वे स्वतः साङ्ख्याः समाश्रिताः, नैयायिकास्ते परतः, सौगतश्चरमं स्वतः इति श्लोकमस्ति। अत्र प्रामाण्यस्य विषये यदि पश्यामः, प्रामाण्यस्य उत्पत्तौ स्वतःस्थं कैः गृह्यते, साङ्ख्यमते गृह्यते, मीमांसकमते गृह्यते।
तदैव परतस्त्वं कैः गृह्यते? बौद्धमते गृह्यते, जैनमते गृह्यते, न्यायवैशेषिकमते च गृह्यते। तदैव ज्ञप्तौ स्वतस्त्वं कैः गृह्यते? जैनमते अभ्यस्तस्थले गृह्यते, सांख्यमते गृह्यते, मीमांसिकमते गृह्यते, बौद्धमते च वेदान्तमते च। ज्ञप्तौ परतस्त्वं कुत्र गृह्यते? बौद्धमते गृह्यते, जैनमते गृह्यते, न्यायवैशेषिकमते ज्ञप्तौ परतस्त्वं गृह्यते। तदेव यदि पश्यामः अप्रामाण्यस्य उत्पत्तौ कुत्र कुत्र स्वतस्त्वं गृह्यते चेत् अप्रामाण्यस्य विषये बौद्धमते स्वतस्त्वं गृह्यते, सांख्यमते अपि स्वतस्त्वं गृह्यते। परतस्त्वं कुत्र गृह्यते? जैनमते गृह्यते, न्यायवैशेषिकमते गृह्यते, मीमांसामते गृह्यते, वेदान्तमते च। तदेव ज्ञप्तौ स्वतस्त्वं कैः गृह्यते इत्युक्ते जैनमते गृह्यते, सांख्यमते ज्ञप्तौ परतस्त्वं। तदेव ज्ञप्तौ न ज्ञप्तौ ज्ञप्तौ स्वतस्त्वं कैः गृह्यते? जैनमते गृह्यते, सांख्यमते गृह्यते। ज्ञप्तौ परतस्त्वं कैः गृह्यते इत्युक्ते बौद्धमते गृह्यते, जैनमते अभ्यस्तस्थले गृह्यते, न्यायवैशेषिकमते गृह्यते, मीमांसकमते गृह्यते, तथा च वेदान्तमते च गृह्यते। सांख्यानां प्रामाण्यवादः कथं वर्तते इति चेत् सांख्याः प्रामाण्य अप्रामाण्योः द्वयोरपि उत्पत्तौ ज्ञप्तौ द्वयोः स्थाने अपि स्वतस्त्वम् एव मन्यन्ते। यतः ते सत्कार्यवादिनः इति खलु सांख्याः अस्माभिः दृष्टमेव खलु। यतः तेषां कारणे एव कार्यं निक्षिप्तं भवति, एवमेव खलु। यस्मिन् कारणे यदुत्पद्यते कार्यं तत्रैव कारणे पूर्वम् अनभिव्यक्तं सत् विद्यमानम् एव उत्पद्यते। सत् कार्यं तत्र सत्, अतः सत्कार्यवादः इति उच्यते, अस्माभिः पठितमेव अस्ति। एवम् इति मतं तेषाम्। इयमेव ते अक्षरशः अनुसरन्तः सत्कार्यवादाख्यम् इति सिद्धान्तं सांख्याः कृतः। ज्ञाने समुत्पद्यमानस्य प्रमाणस्य ते किं वदन्ति? प्रमाणस्य वा अप्रमाणस्य वा स्व उत्पत्तेः पूर्वं तत्रैव ज्ञाने अनभिव्यक्ततया सत्त्वं मन्यमानाः तस्य उत्पत्तौ ज्ञप्तौ च यथा योग्यं ज्ञानोत्पादकग्राहकसामग्रीवर्जं नान्यत् साधनं ते अन्विति। तथा च सत्कार्यवादिनः हि सर्वमेव कार्यजातं सदुत्पद्यते इति मन्यमानाः प्रामाण्य अप्रामाण्यात्मकमपि द्वयं स्वतः एव निश्चितः भवति। न्यायवैशेषिकमते प्रामाण्यवादः कथं भवति अस्माकं मते? नैयायिकास्तु परतः अनुमानादिना ज्ञानस्य प्रामाण्यं ग्राह्यम् उत्पाद्यं च इति वदन्ति। किं वदन्ति? नैयायिकाः परतः अनुमानादिना ज्ञानस्य प्रामाण्यं ग्राह्यम् उत्पाद्यन्ते। प्रामाण्यम् उत्पद्यते अपि परतः एव, ज्ञप्तौ अपि ग्राह्यमपि परतः एव इति। द्वितीय अनुव्यवसायेन प्रामाण्यं ते स्वीकुर्वन्ति। प्रथमम् अयं घटः इति ज्ञानं भवति खलु, ततः ज्ञानज्ञानत्वे इति निर्विकल्पकं भवति, ततः घटमहं जानामि इति अनुव्यवसायः भवति, ततः व्यवसायस्य नष्टत्वात् पुनः घटोऽयम् इति व्यवसायः भवति, ततस्य घटमहं जानामि इति अनुव्यवसायः भवति। तेन प्रामाण्यं गृह्यते इति नैयायिकाः। नैयायिकाः परतः प्रामाण्यवादिनः। ज्ञानगतं प्रामाण्यं च अप्रामाण्यं च द्वयमपि परतः एव उत्पद्यते, ज्ञायते च। ज्ञप्तौ अपि उत्पत्तौ अपि परतः एव तेषां मतम्। ज्ञानस्य या उत्पादकसामग्री ततो भिन्नया सामग्र्या ज्ञाने प्रामाण्यम् उत्पद्यते। ज्ञानस्य या ग्राहकसामग्री ततो भिन्नया सामग्र्या च ज्ञानगतं तत् प्रामाण्यं गृह्यते इति नैयायिकाः। एवमेव ज्ञाने अप्रामाण्यमपि ज्ञानोत्पादकसामग्री भिन्नसामग्र्या उत्पद्यते, ज्ञानग्राहकसामग्री भिन्नसामग्र्या गृह्यते च इति तेषां। न्यायमते ज्ञानोत्पादकसामग्री विषयेन्द्रियसन्निकर्षादिकं, ज्ञानग्राहकसामग्री भवति
प्रत्यक्षप्रमाणं तच्च अनुव्यवसायात्मकं मानसं प्रत्यक्षं भवति। ज्ञाने प्रामाण्य उत्पादकसामग्री गुणः, ज्ञानगतप्रामाण्यग्राहकसामग्री च अनुमानप्रमाणं तच्च सफलवृत्तिजनकहेतुत्वकम् अनुमानं हेतुकम् अनुमानम्। एवं ज्ञाने अप्रामाण्य उत्पादक सामग्री भवति दोषः, अप्रामाण्य सामग्री तु अनुमान प्रमाणमेव तच्च निष्फल वृत्ति जनकत्व हेतुकम् अनुमानम्। तथा च उक्तं न्यायवैशेषिकवादिनः प्रामाण्यवादं निषिद्धत्य ते किं वदन्ति तेषां यावत् इन्द्रिय ज्ञान कारणवशात् उत्पन्नौ गुणदोषौ न ज्ञानस्य स्वतः अवधार्यते न तावत् प्रामाण्य अप्रामाण्ययोः अन्यतरं निश्चीयते न च अनिश्चितयोः व्यवहाराङ्गत्वं तदर्थं च प्रमाण अनुसरणम्। अतः कारणोत्पन्न गुणदोषावधारणादेव द्वयम् अपि आहुः द्वयम् इति सम्बन्धः तत्र मीमांसकाः स्वतः प्रामाण्यं नैयायिकः न अङ्गीकुर्वन्ति, यतः स्वतः एव अस्माभिः दृष्टमेव अस्ति, आचार्यैः उक्तमपि अस्ति, स्वतः एव ज्ञानस्य प्रामाण्ये किं भवति, इदं ज्ञानं प्रमा वा न वा इति संशयः भवति चेत्, यदि स्वतः प्रामाण्यं गृह्यते चेत् प्रथममेव तत्र अनुव्यवसाये निश्चितं भवति चेत् संशयस्य तत्र स्थानमेव न भवति। अतः स्वतोग्राह्यत्वं नैयायिकैः न अङ्गीक्रियते। तदुक्तं तर्कसङ्ग्रहदीपिका अन्नम्भट्टेन स्वतः प्रामाण्यगृहे जलज्ञां प्रमा वा न वा इति अनभ्यासदशायां प्रमात्वसंशयः न भवति, अनुव्यवसायेन प्रामाण्यस्य निश्चितत्वात्। तस्मात् स्वतोग्राह्यत्व अभावात् ज्ञप्तौ च उत्पत्तौ च प्रामाण्यस्य च अप्रामाण्यस्य च परतः ग्राह्यत्वमेव नैयायिकैः अङ्गीक्रियते। बौद्धानां प्रामाण्यवादः किं भवति, बौद्धाः तस्मात् स्वाभाविकं तेषाम् अप्रामाण्यत्वमिष्यतां प्रामाण्यं च परापेक्षम् इति ते वदन्ति। ज्ञानानां स्वाभाविकम् अप्रामाण्यम् इति तेषां वादः। परापेक्षश्च प्रामाण्यम्। अयं च अत्र अभिप्रायः दृष्टव्यभिचारः हि जातेपि विज्ञाने न तावन् निर्विचिकित्सं व्यवहारमाणः दृश्यते यावत् गुणवत् इन्द्रियादिकरणत्वं संवादः वा न दृष्टः। अतः व्यवहारफलं च प्रामाण्यम्, अतः स्वतो प्रामाण्यमेव पराधीनं प्रामाण्यम् इति तेषां मतम्। गुणाभावः एव दोषः इति बौद्धानां मतम्। गुणैः प्रामाण्यं ज्ञानस्य प्रामाण्यं प्रति गुणाः कारणं, कारणाभावे सति तत् कार्यं न जन्यते इति असति गुणे ज्ञानस्य अप्रामाण्यं स्वीक्रियते। तच्च अप्रामाण्यं गुणाभावभूतेन दोषेण लक्ष्यते। ततश्च गुणाभावलक्षितं स्वाभाविकम् अप्रामाण्यं ज्ञानस्य पर्यस्तं भवति। एवञ्च गुणाधीनं ज्ञानस्य प्रामाण्यं गुणाभाव उपलक्षितं स्वाभाविकं च अप्रामाण्यम् इति बौद्धमतं। मीमांसकानां सिद्धान्तः किं भवति, मीमांसकानां मतत्रयम् अस्ति, मतभेदः अस्ति। तत्रापि यद्यपि मतभेदम् अस्ति तदापि सर्वेषामपि सिद्धान्तः किम् अस्ति, प्रामाण्यं स्वतः एव सिद्ध्यति, स्वतोग्राह्यत्वमेव तत्र स्वीक्रियते तैः। तत्र भट्टगुरुमिश्राणां त्रयाणां मीमांसकानां तत् मतभेदे स्थिते सर्वेपि ते स्वतः प्रामाण्यवादिनः एव। ज्ञानस्य या उत्पादकसामग्री सैव ज्ञानगतस्य प्रामाण्यस्यापि उत्पादकसामग्री, किञ्च ज्ञानस्य या ग्राहकसामग्री सैव ज्ञानगतस्य प्रामाण्यस्यापि ग्राहिका इति त्रयेपि इमे मीमांसकसमन्वयाः वदन्ति। यदा या सामग्र्या घटज्ञानं जन्यते तया घटज्ञानगतं प्रामाण्यमपि जन्यते, यया च सामग्र्या घटज्ञानं गृह्यते तया घटज्ञानगतं प्रामाण्यमपि गृह्यते इति तेषां वादः। अतः प्रामाण्यं स्वतः एव उत्पद्यते ज्ञायते च इति तेषां वादः। ज्ञानग्राहकसामग्र्याः तस्याः स्वरूपं तु प्रतिमीमांसकसम्प्रदायः भिन्नम् अस्ति इति अस्माभिः पठितमेव अस्ति। यदा प्रभाकरमते केवलं तत्र
यदा व्यवसायज्ञानमेव कारणं, व्यवसायज्ञानमेव उत्पद्यते समूहालम्बनात्मकम्। अयं घटः घटम् अयं घटः इति अहं जानामि इत्येव उत्पद्यते, तदेव प्रामाण्यरूपेण तत्र स्वीक्रियते इति अस्माभिः दृष्टमेव वर्तते। तदैव मुरारिमिश्राणां मते अनुव्यवसायः एव इति, भाटमते ज्ञाततालिङ्गिकानुमितिरेव इति अस्माभिः पठितमेव अस्ति। तदेव अत्रापि उच्यते। तदा स्वतः सर्वप्रमाणानां प्रामाण्यम् इति गम्यतां न हि स्वतो सती शक्तिः कर्तुम् अन्येन शक्यते इति तेषां श्लोकः अपि वर्तते। श्रीकुमारिलभट्टानां मते ज्ञाने अन्यनिरपेक्षमेव प्रामाण्यम् उत्पद्यते। प्रामाण्यस्य उत्पत्तौ स्वतस्त्वं सिद्ध्यति, तदा ज्ञप्तौ स्वतस्त्वं तु इदं भवति। ज्ञानम् अतीन्द्रियम् इति भाट्टं मतं। तच्च ज्ञानम् उत्पन्नं स स्वस्य विषये ज्ञाततारूपं कमपि धर्मम् उत्पादयति खलु, ते अस्माभिः पठितमेव। तदा ज्ञातता प्रत्यक्षेण गृह्यते, घटमहं जानामि इति। अनया च प्रत्यक्षीकृतया विषयगतया ज्ञाततया घटादिविषयकं ज्ञानम् अनुमीयते। यदा अहं घटे विषयकज्ञानवान् तथाविध ज्ञाततावत्वात् इति अनुमानम्। अत्र ज्ञाततारूपहेतुना अतीन्द्रियस्य ज्ञानस्य अनुमानकाले तज्ज्ञानगतं प्रमात्वम् अथवा प्रामाण्यमपि स्वयमेव ज्ञायते इत्यतः प्रामाण्यस्यापि प्रामाण्यस्य ज्ञप्तावपि स्वतस्त्वमेव तत्र सिद्धं भवति तेषाम्। तदैव यदि प्राभाकरमते पश्यामः चेत् प्राभाकरमते ज्ञानं स्वग्राह्यमेव भवति। तदा हि ज्ञानं ज्ञातृ ज्ञान ज्ञेयानि इति त्रिपुटीकरणमस्ति खलु। माता मितिः मेयम् इति वर्तते खलु, अस्माभिः पठितमेव अस्ति। अस्य मते व्यवसायात्मकमेव सर्वं ज्ञानं भवति। तदा हि अयं घटः घटमहं जानामि इत्यादिभिः व्यवहारैः स्वं स्वज्ञेयं स्वज्ञातारश्च ज्ञानं विषयीकरोति इति आवति। एवं ज्ञानेन अथवा प्रमया प्रमेव विषयीक्रियते इति। प्रमा स्वयमेव प्रमात्रस्य प्रकाशः स्वयमेव प्रकाशयति। यदा दीपं स्वयमेव प्रकाशयति तस्य प्रकाशार्थम् अन्यस्य कस्यचित् अपेक्षा न भवति। तदेव ज्ञानमिति स्वयमेव प्रकाशः भवति। मुरारिमिश्रमते तु अतीन्द्रियस्य ज्ञानस्य प्रथम अनुव्यवसायमेव अनुसायनेन ग्रहणम् इति तत्र उक्तमस्ति। अनुव्यवसायेन ज्ञानस्य ग्रहणकाले तेन सहैव प्रामाण्यरूपा ज्ञानगतप्रकारता अपि गृह्यते इति। तत्र प्रामाण्य ज्ञप्तौ च तद्गतप्रामाण्यं च उभयमपि एकेनैव अनुव्यवसायेन ज्ञायते। ज्ञाने अनुव्यवसायेन प्रकाशमाने सति तद्गतं प्रामाण्यमपि प्रकाशते इति। प्रामाण्यं न पृथक् प्रकाशम् अपेक्षते। एवञ्च प्रामाण्यस्य ज्ञप्तौ च स्वतस्त्वमपि सिद्धं तेषां मते। एवञ्च सर्वेषामपि मीमांसकानां मते तज्ज्ञानविषयकज्ञानेन तत्तज्ज्ञानप्रामाण्यं गृह्यते। इदमेव प्रामाण्यस्य ज्ञप्तौ अपि स्वतस्त्वम् इति मीमांसकाः वदन्ति। अप्रामाण्यं तु परतः प्रामाण्यविषये चर्चा आसीत् खलु। अप्रामाण्यं तत् प्रामाण्यं नास्ति, अप्रामाण्यम् इति प्रथमे उक्तवती। ज्ञानगतम् अप्रामाण्यं परतः एव उत्पद्यते ज्ञायते च इति प्राभाकरेभ्यः अन्यत्र मीमांसकाः। गुरूणां मतं नास्ति, अन्यत्र मीमांसकानां मतं किमस्ति? ज्ञानगतम् अप्रामाण्यं तु परतः एव ज्ञायते गृह्यते च। ज्ञप्तवपि उत्पत्तौ अपि परतः एव। प्राभाकरासु सर्वं ज्ञानं परमात्मके वदन्तः अप्रामाण्यं क्वचिदपि ज्ञाने नोत्पद्यते इति अप्रामाण्यं स्वीकुर्वन्ति। ज्ञानोत्पादकसामग्री भिन्नसामग्र्या एव ज्ञाने अप्रामाण्यत्वम् उत्पद्यते गृह्यते। अतः अप्रामाण्यस्य परतस्थं समागतम्। तदा न्यायमते तदेव अत्रापि दोषः एव। अप्रामाण्य दोषोत्पादकसामग्री इति भाटैः मुरारिमिश्रैश्च स्वीकृतमेव अस्ति। अप्रामाण्यग्राहकसामग्री तु भाट्टमते मिश्रमते च अनुमानादिकम्। एवञ्च ज्ञानगतस्य अप्रामाण्यस्य उत्पादकसामग्री ग्राहकसामग्री च प्रामाण्य उत्पादकग्राहकसामग्रीतः भिन्ना इति वार्तस्थं सिद्ध्यति तेषां मते। मीमांसकानां मते अप्रामाण्यस्य विषये तु उत्पत्तौ ज्ञप्तौ च परतस्थं सिद्ध्यति। न्यायमते तु प्रामाण्यम् अप्रामाण्यं च उत्पत्तौ ज्ञप्तौ च द्वय उभयोः स्थानमपि परतस्थं अङ्गीक्रियते। भाट्टमीमांसकानां यः प्रामाण्यवादः सः फलतः अनुसृतः वेदान्तिभिः अपि।
तत्र प्रणाली इति किञ्चित् विद्यते वेदान्तपरिभाषायां धर्मराजध्वरीन्द्रैः विरचिता तत्र किञ्चित् प्रणाली विद्यते विचारे क्रियमाणे तु स्वतः प्रामाण्यं परतश्च अप्रामाण्यम् इत्येतत् उभयमीमांसकाभीष्टं मतमेव परिपुष्टं सत् अन्यमतीयपरितुष्ट्यहारकं विराजते इति लिखितमासीत् वेदान्तिभिरपि तदेव गृह्यते नैयायिकमध्ये अस्माकं मध्ये परतो ग्राह्यत्वं प्रामाण्यमिति प्रामाण्यस्य उत्पत्तिः ज्ञप्तिः अपि अस्माकं परतो ग्राह्यत्वमेव भवति इति भागः। धन्यवादः। नमस्कारः।